कृष्णो रक्षतु मां चराचर गुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहता कृष्णाय तस्मै नमः। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे भक्तिरचञ्चलास्तु भगवन् हे कृष्ण तोभ्यं नमः हे कृष्ण तोभ्यं नमः। नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वया संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षा कक्षाणां परतया योगस्य भाषा संस्कृतम् इति विषयम् आधृत्य प्रेरणा सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते सत्रे अस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अस्ति। अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य समुपासकाः अस्मन्मध्ये समागताः सन्ति। श्रीमन्तः डॉक्टर उदयन हेगड़े वर्याः महोदयस्य परिचयं वयम् अग्रे ज्ञास्यामः एव। अत्र भवतां स्वागतम् अस्ति। अस्तु, एतस्य कार्यक्रमस्य निर्विघ्नतापूर्ण समाप्तिः भवेत् तदर्थं वयं मङ्गलम् आचरामः। अतः वैदिक मङ्गलाचरणं कर्तुं संदीप शुक्ल महोदयम् आकारयामि। ओम श्री गणेशाय नमः, श्री सरस्वत्यै नमः, श्री वेदपुरुषाय नमः। हरिः ओम साधासस्पातिमद्भूतं प्रियामिन्दरस्या काम्यं सानिं मेधाभाया सी गुस्सा जाम मेधान देवागाढ़ा गीतारश्चोपासते तायामामदिया मेधाया गणे मेधाभिनं कुरुस्वाहा मेधां मे वरुणो दधातु मेधामग्निः प्रजापतिः मेधामिन्द्रश्च वायुश्च मे धाता दादातु मे स्वाहा। हरिः ओम। अस्तु, धन्यवादः। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। मातुः सरस्वत्याः कृपाप्रसादं प्राप्तुं सरस्वती वन्दनां कर्तुं कुमुदझा महोदयाम् आकारयामि। आं महोदय। झा महोदय। नमो नमः महोदय। कुमुद झा महोदय अथवा कुमुद शर्मा? भवत्याः अस्ति तर्हि भवती गायतु। अत्र नाम तदेव आसीत्, गायतु भवती। अस्तु महोदय। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता
या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम् हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवती बुद्धिप्रदां शारदां विद्याप्रदां शारदां सद्बुद्धिप्रदां शारदां। धन्यवादः महोदय। सर्वेभ्यः नमो नमः। शोभनं सरस्वती वन्दनां कृतवत्यै महोदयायै कोटिशः धन्यवादाः। संस्थानमेतत् जयतु भुवि उत्तरप्रदेशजमद्भुतम्। संस्थानस्य शोभां वर्धयन्ति संस्थान गीतिकां गातुं गंगोत्री महोदयाम् आह्वयामि। सर्वेभ्यो नमो नमः। धन्यवाद महोदय। श्रुति सार भार विचार हारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषि मुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतं। संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतं। वसुधादि कवि कमनीय रचना सारकं गुडी मंदिरं भवभूति पंचम वेद भारत भाव भावन चंदिरं कवि कालिदास कला कलापं दर्शयत् कवि संस्कृतं। संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतं। प्राकृत कवित्व विकासकं मृदुपालिकाव्य विभावकं पुरुषार्थ पथ संसर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनं लौकिकं बुधभावितं। संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतं। योग प्रयोग पुरोहितादि सुराष्ट्र वैभव रक्षकं निद्रानिमीलित चक्षुषां द्रुतमेव नेत्र विमोचकं साहित्य दर्शन मूल भित्ति नवीन कवि गुण शोधकं। संस्थानमेतज्जयतु
अद्भुतम्। धन्यवाद महोदय, धन्यवाद सर्वेभ्यो, नमो नमः। नमस्कारः, धन्यवादः। एकं निवेदनम् अस्ति, यदा वयम् अत्र स्वस्य प्रस्तुतिं दद्मः तदा स्वस्य चलचित्रम् अपि उद्घाट्य अत्र उपविशामः, अथवा यदि सर्वे उद्घाटयितुं शक्नुवन्ति तर्हि कृपया स्वस्य चलचित्रम् उद्घाट्य एव उपविशन्तु। अस्तु महोदय, अस्तु। नमो नमः महोदय। अस्तु, अभिनन्दनं हे देव तव, शुभवन्दनं क्रियते, मम मानसी अतिलालसा, तव वन्दनं क्रियते, तव वन्दनं क्रियते। अधुना स्वागतगीताय गायत्री शाङ्खला महोदयाम् आकारयामि। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनं। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनं। शब्दपुष्पैराचरामः, शब्दपुष्पैराचरामः श्रीमतामभिनन्दनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। भवन्तो निरतः सदा सुरभारती समुपासने, अमृतकामरता वाङ्मय पयः सागर मन्थने। दर्शनं भवतां किमपि पुण्योदयस्य निदर्शनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय, प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय, प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय, नयनदीपैर्वयं कुर्मो मतिमतां नीराजनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। यथा ज्योतिष्मती जाता निशा शशिना शोभते, भवद्भिर्विहिता तथा धन्या सभेयं मोदते। भवद्भिर्विहिता तथा धन्या सभेयं मोदते। उपकृता कुरुते सतां भवतां हि गुणगण कीर्तनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। शब्दपुष्पैराचरामः श्रीमतामभिनन्दनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। धन्यवादः। धन्यवादः। सुमधुरेण कण्ठेन स्वागतगीतं गीतवत्यै भगिन्यै सादरं धन्यवादाः। स्वागतं स्वागतं शुभ स्वागतं, स्वागतं हे मान्यवर स्वागतम्। अत्र समागतेभ्यः अतिथेभ्यः स्वागतं कर्तुं मुख्यवक्ता महोदयस्य परिचयं कारयितुम् अथ च संस्थानस्य वृत्तकथनं च वक्तुम् अहं संस्थानस्य कुशल समन्वयकं श्रीमन्तं दिव्यरञ्जन महोदयं निवेदयामि। वन्दे संस्कृतमातरम्। वाग्देव्याः सरस्वत्याः कृपया उत्तर प्रदेश संस्कृत संस्थान माध्यमेन
अद्य प्रेरणासत्रं समायोज्यते। तत्र महर्षस्य विषयः यत् ये अद्यतनसत्रस्य सम्माननीयाः प्रेरकाः सन्ति, येषां पाथेयम् अथ च जीवनानुभववचांसि वयमद्य श्रोष्यामः, ते सन्ति राष्ट्रीयसंस्कृतविश्वविद्यालयस्य तिरुपतेः व्याकरणविभागस्य सहायकाचार्याः आदरणीयाः डॉक्टर उदयन हेगड़े वर्याः। एते महोदयाः संस्कृतं सरलतया सम्यक्तया च वक्तुं समर्थाः। अथ च यदि वयं वदामः संस्कृतम् एव एते जीवन्तः सन्ति, मातृभाषारूपेण संस्कृतम् एव व्यवहरन्ति, बहूनां पुस्तकानां अत्र लेखनमपि एते कुर्वन्, अथ च बहुषु शोधसङ्गोष्ठिषु सम्मेलनादिकेषु एते महोदयाः भागग्रहणं कुर्वन्ति। एतेषां विचारान् श्रुत्वा जनाः लाभान्विताः भवन्ति। एतेषां महोदयानाम् अहमत्र उत्तरप्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। अथ च अस्माकं संस्थानस्य मान्यनिदेशकवर्याणां समेषामपि अधिकारिणाम् अत्र अहं स्वागतं व्याहरामि। अथ च अस्माकं प्रशिक्षणप्रमुखानां, प्रशिक्षणसमन्वयकानाम् अहर्निशं परिश्रमं कुर्वतां समेषामपि अस्माकं प्रशिक्षकाणाम्, अथ च यान् विना इयं योजना न कदाचिदपि सफली भवेत्, एतादृशाणां समेषामपि सरस्वती साधनतत्पराणां प्रशिक्षुणां च हार्दं स्वागतं व्याहरामि। यद्यपि भवन्तः सर्वेपि संस्थानेन सह परिचिताः सन्ति, पुनरपि ये किञ्चित् न जानन्ति, तदर्थं किञ्चित् सामान्येन अत्र अहं वृत्तं प्रस्तौमि। संस्थानस्य यदा प्रवृत्ति स्थापना अभवत्, तदारभ्य एकं लक्ष्यं संस्कृतभाषायाः प्रचारप्रसारः, अथ च अस्माकं संस्कृतभाषा या भारतीयभाषा अस्ति, सा कथम् अस्माकं समेषामपि दैनन्दिनी व्यवहारिकी भाषा भवतु इति धिया सर्वाणि कार्याणि अत्र प्रचलन्ति। तेषु कार्येषु काश्चन योजनाः तत्र मुख्याः वर्तन्ते। यथा एषा योजना ऑनलाइन माध्यमेन संस्कृतकक्षाः। अनया योजनया छात्राः स्वसमयानुगुणं स्वसौकर्यानुगुणं स्वस्थाने एव स्थित्वा ऑनलाइन माध्यमेन संस्कृतं पठन्तः सन्ति। न केवलं भारतस्य एव छात्राः, अपि तु विदेशादपि बहवः छात्राः अत्र पठन्ति, अपठन् च। अस्य योजनायाः मुख्यम् एतदेव उद्देश्यं यत् ये संस्कृतं पठितुम् इच्छन्ति, परं समयाभावात् सौकर्याभावात् कदाचित् संस्कृतं न पठितुं पारयन्ति, तेषां कृते अवसरः। प्रतिमासं 20 दिवसात्मिका एषा योजना, अथ च 20 दिवसात्मकम् एकं सत्रं प्रचलति। अत्र स्तरद्वयं, प्रथमस्तरम् अथ च द्वितीयम्।
प्रथमस्तरम् उत्तीर्य छात्राः पुनः स्तरे भागग्रहणं कुर्वन्ति अथ च संस्कृतशिक्षणं कुर्वन्ति। तथैव एका प्रदेशव्यापिनी योजना सम्पूर्णेऽपि उत्तरप्रदेशे सर्वेष्वपि जनपदेषु गृहे गृहे संस्कृतम् इति योजना प्रचलति। अनया योजनया छात्राः ऑफलाइन माध्यमेन एव संस्कृतशिक्षणं कुर्वन्ति। एषा योजना प्राय पाठशालासु, विद्यालयेषु, आंगनवाड़ी केन्द्रेषु प्रचलति। योजनायाः नाम्ना एव ज्ञानं भवति, अस्य उद्देश्यं गृहे गृहे संस्कृतम्। पुनः च अस्माकं संस्कृते निहिताः विद्याः सन्ति, ताः सुरक्षिताः भवेयुः। एतदर्थम् ऑफलाइन माध्यमेन एव योगकक्षाः, ज्योतिषकक्षाः, पौरोहित्यकर्मकाण्डादि कक्षाः अपि प्रचलन्ति। तथैव ये छात्राः संस्कृत विषयम् आधृत्य यूपीएससी परीक्षां लिखितुम् इच्छन्ति, तेषां कृते अपि अत्र कक्षाः प्रचलन्ति। एतासां कक्षाणां प्रामुख्यं ध्यातव्यं यत् सर्वाः अपि कक्षाः, सर्वाः अपि योजनाः निःशुल्कत्वेन एव प्रचलन्ति। अत्र कश्चन शुल्कः नास्ति। पुनः संस्कृत सम्मेलनानि, शोधसंगोष्ठयः, पुस्तकानां, पत्रपत्रिकाणां च प्रकाशनम्, अस्माकं ये गुरवः सन्ति, विद्वांसः, तेषां विदुषां सम्माननं, छात्राणाम् उत्साहवर्धनाय विविधाः प्रतियोगिताः, एतादृशाः बहवः कार्यक्रमाः संस्थानमाध्यमेन प्रचलन्ति। तत्र भवन्तः समेपि सहायकाः एव। यदि भवन्तः सहायकाः न भवेयुः चेत् कदाचित् एकापि योजना सफली न भवेत्। एतदर्थं पुनरेकवारम् उत्तरप्रदेश संस्कृत संस्थान पक्षतः भवतां समेषां स्वागतं व्याहरन् अथ च शुभकामनाः प्रयच्छन् स्वां गिरां विरमामि। धन्यवादः। कोटिशः धन्यवादाः महोदय। भवतः अपि अस्मिन् सत्रे हार्दिकं स्वागतं करोमि। येषां पादाः सततं गच्छन्ति, येषां श्रमः अविरामः, तेषां विजयः आश्वासितः। एषः एव घोषितः परिणामः, एषः एव घोषितः परिणामः। अस्माकं छात्राः विगतेषु 10 दिवसेषु बहु किमपि पठितवन्तः, ज्ञातवन्तः च। अतः वयं किञ्चित् छात्राणां प्रस्तुतिं पश्यामः। सर्वप्रथमं गीतायाः 12 अध्यायस्य श्लोकानां वाचनं कर्तुम् आद्विकम् आह्वयामि। नमो नमः। मम नाम अद्विकः। अहं कक्षायां पठामि। अहं गीताश्लोकान् श्रावयामि। ओम नमो भगवते वासुदेवाय। अथ 12 अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाक्षरव्यक्तं तेषां के योगवित्तवा। श्री भगवानुवाच मय्यावेश्य मनो ये मां नित्या उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मता। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थ अचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समभूतया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रता। क्लेशोऽधिकतरस्तेषां
अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्यवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येव योगेन मम उपासते तेषामहं समुद्धर्तां मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया वेशितचेतसां मय्येव मनादस्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अथ ऊर्ध्वं न संशय अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैदप्यशक्तोऽसि कर्तुं न भोगमाश्रितः सर्वकर्मकरत्यागस्ततः कुरु यतात्मवान् श्रेयो हि जानव्यभ्यासात् ध्यानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्ततः कुरु यतात्मवान् धन्यवादः नमो नमः नमो नमः बहुशः धन्यवादाः अतिशोभनम् अनन्तरं स्वस्य कक्षागतम् अनुभवं वक्तुं धैर्यशील महोदयम् आह्वयामि। हरि ओम सर्वेभ्यो नमो नमः। अहं पुण्यपत्ने महाराष्ट्रात् धैर्यशील दगडे अस्मि। अस्माकम् आचार्यः अस्ति सत्यं मिश्रा महोदयः। सः संस्कृतं बहु सम्यक् पाठयति। सः प्रतिदिनं पञ्चाङ्ग श्लोक सुभाषितच्च पाठयति। श्लोकस्य सुभाषितस्य अर्थ संस्कृतेन पाठयति। आनन्देन सर्वे पाठनं कुर्वन्ति। महोदय प्रतिदिनि नूतनानि सुभाषितानि उदितुं प्रेरयति। अतः अस्माकं सुभाषितानां विषयेषु च तेषां भावार्थेषु च अध्ययनं भवति। सः सर्वेषाम् उपरि प्रतिक्षणम् अवधानं ददाति। पुनः पुनः अभ्यासं कारयति। तेन शब्दाः स्मरणे तिष्ठन्ति। संस्थानस्य अभ्यासक्रमः बहु सुन्दराः रचिताः सन्ति। एतस्य कारणेन सर्वेषां कृते बहु धन्यवादः। आचार्येभ्यः अपि बहु धन्यवादः। पुनः एकवारम् उत्तरप्रदेश संस्कृतसंस्थानाय धन्यवादं ददामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। शोभनं, धन्यवादः महोदय। वयं प्रतिदिनं कक्षायां सुभाषितानां वाचनमपि कुर्मः। अतः सुभाषितवाचनं कर्तुं खुशी मौर्याम् आकारयामि। नमो नमः सर्वेभ्यः। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूर्खैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम् विदेशेषु धनं विद्या व्यसनेषु धनं मतिः परलोके धनं धर्मा शीलं सर्वत्र वै धनं विद्या ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनाद् धर्मस्ततः सुखम् प्रथमेनार्जिता विद्या द्वितीयेनार्जितं धनं तृतीयेनार्जितं पुण्या चतुर्थे किं करिष्यति पुस्तकस्था तु या विद्या परहस्तगतं धनं
कार्यकाले समुत्पन्ने नाशा विद्या न तद्धनम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। नमो नमः सर्वेभ्यः। शोभनं, धन्यवादाः। अधुना वयम् एकलगीतं शृणुमः। गीतं गातुम् अहं सुभाष पाण्डेय महोदयम् आह्वयामि। सुभाष पाण्डेय महोदय। नमो नमः, सर्वेभ्यो नमः। ॐ वर्णानामर्धसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रिया अवनितलं पुनरवतीर्णा स्यात् संस्कृत गंगाधारा अवनितलं पुनरवतीर्णा स्यात् संस्कृत गंगाधारा धीर भगीरथ वंशोऽस्माकं धीर भगीरथ वंशोऽस्माकं वयं तु कृत निर्धारा संस्कृत गंगाधारा जय संस्कृत गंगाधारा संस्कृत गंगाधारा जय संस्कृत गंगाधारा निपपतु पंडित हर शिरसी निपपतु पंडित हर शिरसी प्रवहतु नित्यमिदं वचसी प्रवहतु नित्यमिदं वचसी प्रविशतु वैयाकरणमुखं पुनरपि वहतां जनमनसि पुत्र सहस्रं समुद्रितं स्यात् पुत्र सहस्रं समुद्रितं स्यात् यान्तु च जन्म विकारा संस्कृत गंगाधारा जय संस्कृत गंगाधारा ग्रामं ग्रामं गच्छामः संस्कृत शिक्षां यच्छामः ग्रामं ग्रामं गच्छामः संस्कृत शिक्षां यच्छामः सर्वेषामपि तृप्तिहितार्थं स्वक्लेशं नहि गणयेन कृते प्रयत्ने किं न लभेत कृते प्रयत्ने किं न लभेत एवं सन्ति विचारा संस्कृत गंगाधारा जय संस्कृत गंगाधारा या माता संस्कृति मूला या माता संस्कृति मूला यस्या व्याप्तिः सुविशाला वाङ्मय रूपा सा भवतु लसतु चिरं सा वाङ्माला वाङ्मय रूपा सा भवतु लसतु चिरं सा वाङ्माला सुरवाणीं जनवाणीं कर्तुं सुरवाणीं जनवाणीं कर्तुं यतामहे कृतिशूरा संस्कृत गंगाधारा जय संस्कृत गंगाधारा यवनितलं पुनरवतीर्णा स्यात् संस्कृत गंगाधारा धीर भगीरथ वंशोऽस्माकं धीर भगीरथ वंशोऽस्माकं वयं तु कृत निर्धारा संस्कृत गंगाधारा
जय संस्कृत गंगा धारा, संस्कृत गंगा धारा, जय संस्कृत गंगा धारा। इति श्री नारायण भट्ट महोदय विरचितं संस्कृत गीतम। नमो नमः। शोभनम, धन्यवादः महोदय। यथा चित्तं तथा वाचो, यथा वाचस्तथा क्रियाः, चित्ते वाचि क्रियायाञ्च साधूनाम् एकरूपता। अधुना सः कालः समागतः यस्य प्रतीक्षा वयम् औत्सुक्येन कुर्वन्तः स्मः। अहम् अधिकं कालं न स्वीकृत्य साक्षात् संस्कृत समुपासकान् वैयाकरणाचार्यान् श्रीमतः डॉक्टर उदयन हेगड़े महोदयान् सादरं विनिवेदयामि यत् स्वीयेन आशीर्वचनेन अस्मान् अभिषिञ्चन्तु। सर्वेभ्यः नमस्काराः। मम वाक्यानि श्रोतुं शक्यानि इति चिन्तयामि। आम्। शुभसायङ्कालः। अद्य वयम् उत्तरप्रदेशसंस्कृतसंस्थानेन प्रचाल्यमानस्य सद्यस्क संस्कृतभाषाशिक्षणकक्षायाः कक्षाः प्रचलन्ति, तासां कक्षाणाम् अद्य वयं कार्यक्रमे समुपस्थिताः स्मः। सर्वेपि प्रायः भवन्तः विषयं जानन्ति। अद्यतनः विषयः योगस्य भाषा संस्कृतम् इति। प्रायः अहं चिन्तयामि अस्मिन् सत्रे सः विषयः किमर्थं स्वीकृतः स्यात् इति आयोजकैः प्रायः, यतः आगामिनि 21 दिनाङ्के वयं समग्रे विश्वे विश्वयोगदिनस्य आचरणं कुर्मः। योगः इति विषयः इदानीं यत्र समग्रे जगति यस्य आचरणं क्रियते, सः विषयः अस्माकं तु भारतीयानाम् अस्माकं सः नूतनः नास्ति, किन्तु जगतः कृते इदानीं केभ्यश्चित् वर्षेभ्यः यस्मिन् वर्षे विश्वसंस्थायाम् एतस्य घोषणं जातं योगदिनम् आचरणीयमिति, तदनन्तरं महता प्रमाणेन समग्रे भारते विश्वे च योगदिनस्य आचरणं वयं सर्वत्र कुर्वन्तः स्मः। किन्तु अस्माकम् अद्यतनः विषयः योगः इति विषयः नास्ति। अस्माकं विषयः योगस्य भाषा संस्कृतम् इति। यतः वयं सर्वेपि संस्कृतछात्राः, वयं परस्परं संस्कृतेन सम्भाषणं कुर्मः। अस्माकम् अध्यापकाः अस्मान् संस्कृतसम्भाषणं बोधितवन्तः। अतः इतः परम् अस्माकं सङ्कल्पः भवेत्। कः सङ्कल्पः? अस्माभिः सर्वदापि संस्कृतभाषया एव सम्भाषणं करणीयम् इति। यः विषयः स्वीकृतः अस्ति इदानीं योगस्य भाषा संस्कृतम्। योगः सर्वैः ज्ञातः। योगः वयं प्रतिदिनं योगं कुर्मः, योगासनं कुर्मः इति वदामः, किन्तु वयं प्रायः न जानीमः यत् योग आसनं क्रियते तत्तु केवलम् एकः प्रकारः इति। अष्टाङ्गयोगः इति प्रसिद्धः अस्ति। प्रायः वयं केचन तद्विषये पठितवन्तः अपि स्याम। 8 अङ्गानि सन्ति योगस्य इति वयं जानीमः। यमः, नियमः, आसनं, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधिः इति अष्टाङ्गयोगः इति प्रसिद्धः अस्ति। एषः विषयः किं सम्बद्धः? योगशास्त्रसम्बद्धः। योगशास्त्रम् इति अस्माकं प्राचीनैः ऋषिभिः एकं शास्त्रं रचितं। शास्त्रस्य शास्त्रपद्धतिः अनुसृता आसीत्। वयं प्रसिद्धं श्लोकं जानीमः, योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि इति अस्माकं व्याकरणशास्त्रे एषः मङ्गलश्लोकः। पतञ्जलिमुनिः किं रचितवान् इत्युक्ते सः योगशास्त्रम्, अनन्तरम् आयुर्वेदः, तदनन्तरं व्याकरणमहाभाष्यम् इति एतानि 3 तेन रचितानि इति अस्माकं श्रद्धा अस्ति। इदानीं वयं पश्यन्तः स्मः, सर्वत्र
योगस्य प्रचारः अस्ति समग्रे देशे विभिन्नेषु राज्येषु विदेशेषु अपि सर्वत्र योगस्य प्रसिद्धिः अस्ति। सर्वे किं चिन्तयन्ति? योगः इत्युक्ते योग आसनमेव इति चिन्तयन्ति। वस्तुतः योगः इति पदस्य केवलं योग आसनम् इत्येव अर्थः नास्ति। योगः इति शब्दस्य कः अर्थः इत्युक्ते वयं यदि व्याकरणदृष्ट्या पश्यामः योगः इत्यस्य सम्बन्धः इति सामान्यतः अर्थः वक्तुं शक्यते। युजिर् इति युज् धातुः तस्य सम्बन्धः इति सामान्यतः अर्थः युजिर् योगे इति धातुपाठे व्याकरणशास्त्रे अस्ति। तर्हि योगः इति एकस्य पदस्य बहवः अर्थाः सन्ति। एकः अर्थः योगासनम् इति यत्र वयम् अष्टाङ्गेषु एकः आसनशब्दः अस्ति योग आसनम् इति वदामः। बहुत्र सामान्यलौकिकव्यवहारेपि वदामः भवतः योगः बहु सम्यक् अस्ति इत्युक्ते कस्मिन् अर्थे प्रादेशिकभाषायां भाग्यं बहु सम्यक् अस्ति इति वक्तुमपि कदाचित् योगः इति पदस्य प्रयोगः भवति। एवं योगः इति पदस्य बहवः अर्थाः सन्ति। वयं यत् प्रसिद्धं योगशास्त्रमस्ति तत्र योगशब्दस्य विषये किम् उक्तं? योगः चित्तवृत्तिनिरोधः इति उक्तमस्ति। योगः नाम कः? योगः चित्तवृत्ति, चित्तं नाम अस्माकं मनः, मनसः या वृत्तिः सञ्चारः भवति, अस्माकं मनः अत्रैव न भवति। वयम् अत्र व्याख्यानं भाषणं शृणुमः किन्तु अस्माकं मनः अन्यत्र कुत्रापि भवति कदाचित्। तथा न भवेत्। यस्य विषयस्य वयम् अध्ययनं कुर्मः तस्मिन् एव विषये अस्माकं मनः अपि भवेत्। अतः योगः कः भवति? चित्तवृत्तिनिरोधः योगः इति तत्र योगशास्त्रे तस्य लक्षणम् उक्तमस्ति। एवमेव तस्य आरम्भे, ग्रन्थस्य आरम्भे अथ योगानुशासनम् इति योगस्य अनुशासनम् अस्ति। योगशास्त्रे योगस्य अनुशासनं कृतमस्ति। अत्र अस्माकं विषयः अस्ति योगस्य भाषा संस्कृतम् इति। तर्हि योगः भवतु, संस्कृतभाषायाः आवश्यकता का अस्ति इत्युक्ते योगशास्त्रं यदस्ति तस्य रचनं नाम तस्य ग्रन्थाः, योगशास्त्रग्रन्थाः संस्कृतभाषया एव सन्ति। बहवः ग्रन्थाः सन्ति योगशास्त्रस्य। हठयोगप्रदीपिका इत्यस्ति, योगसूत्राणि सन्ति। एवं बहवः ग्रन्थाः ये सन्ति ते सर्वेपि संस्कृतभाषया एव सन्ति। अतः संस्कृतभाषां वयं यदि न जानीमः तर्हि वयं योगशास्त्रस्य अवगमनं प्राप्तुं न शक्नुमः। किम् उक्तमस्ति? पतञ्जलिमुनिः किम् उक्तवान्? यमः इत्युक्ते किं, कः? नियमः नाम कः? प्राणायामः कथं भवेत्? धारणं कथं? समाधिः कथम्? इति एकैकस्यापि लक्षणं, डेफिनेशन् इति आङ्ग्लभाषया यद् वदामः तत्सर्वं तत्र योगशास्त्रे विस्तृतरूपेण दत्तमस्ति। तत्सर्वं ज्ञातव्यं चेत् कः उपायः? संस्कृतज्ञानमेव उपायः। संस्कृतभाषां वयं सम्यक् जानीमः चेत् ततः अग्रे वयं योगशास्त्रस्य अध्ययनं कर्तुं शक्नुमः। इदानीं वयं प्रायः 21 दिनाङ्के समग्रे भारते सर्वेषु राज्येषु योगासनानि कुर्मः। तत्तु सम्यक् एव। योगासनम् अत्यन्तम् अपेक्षितं। प्रसिद्धं वाक्यमस्ति खलु, शरीरमाद्यं खलु धर्मसाधनम् इति। अस्माभिः अस्माकं जीवनं सम्यक् यापनीयं चेत् शरीरस्य स्वास्थ्यं सम्यक् रक्षणीयं। शरीरस्य स्वास्थ्यं कथं सम्यक् रक्षितं भवति? स्वस्थे शरीरे स्वस्थं मनः इति वाक्यमस्ति। शरीरं स्वस्थमस्ति चेत् तर्हि मनः अपि स्वस्थं भवति, अस्माकं कार्याणि अपि वयं सम्यक् कर्तुं शक्नुमः। यदि मनः नाम शरीरं स्वस्थं नास्ति तर्हि सर्वत्र क्लेशाः भवन्ति। सम्यक् भवेत्, शरीरं सम्यक् भवेत्, तन्निमित्तं योगः अत्यन्तम् आवश्यकः। योगः इत्युक्ते केवलं योग आसनं न, अन्यानि यानि सन्ति, यमः, नियमः, आसनं, प्राणायामः इति 8 अङ्गानि यानि सन्ति तेषां सर्वेषाम् अङ्गानामपि आवश्यकता भवति। तेषाम् अङ्गानाम् अध्ययनं, अष्टाङ्गयोगस्य अध्ययनं कथं भवेत्?
इत्युक्ते संस्कृतभाषाज्ञानद्वारा एव भवति। अतः एव अस्य सत्रस्य विषयः दत्तः योगस्य भाषा संस्कृतम्। 10 दिनानि अतीतानि वयं संस्कृतसम्भाषणं किञ्चित् पठितवन्तः। इतोपि अग्रे वयं संस्कृतभाषायाः व्याकरणस्यापि अध्ययनं कर्तुं शक्नुमः। अथवा वयं यदिच्छामः संस्कृतभाषायां बहूनि शास्त्राणि इति भवन्ति। व्याकरणशास्त्रं, न्यायशास्त्रम्, अलङ्कारशास्त्रं, साहित्यशास्त्रम् इति नामान्तरम्, एवमेव योगशास्त्रं, वेदान्तः, एवं बहूनि शास्त्राणि सन्ति। तेषां सर्वेषां शास्त्राणां वयम् अध्ययनं कर्तुं शक्नुमः। अस्मतः विद्यमानः योगदिवसः। अतः योगशास्त्रस्य अध्ययनं वयम् अस्मिन् सुमुहूर्ते 21 दिनाङ्के यत्र विश्वयोगदिनमस्ति तस्मिन् दिने वयं योगशास्त्रस्य अध्ययनस्य आरम्भं कर्तुं शक्नुमः। अस्माकं शिक्षकाः सन्ति ये अस्मान् अत्र पाठितवन्तः। दिव्या महोदया अस्ति, ओमदत्त द्विवेदी महोदयः अस्ति, आस्था महोदया अस्ति, दीपमाला महोदया अस्ति, सत्यमिश्र महोदय, एवम् अन्येपि ये अध्यापकाः अस्मान् पाठितवन्तः ते सर्वेपि एतद्विषये अस्माकं साहाय्यं कर्तुं शक्नुवन्ति। यत् किमपि संस्कृतसम्बद्धं किमपि भवेत् ते सर्वे अध्यापकाः अवश्यम् अस्माकं साहाय्यं कुर्वन्ति। इतोपि अग्रे अस्माभिः अध्ययनं करणीयं, संस्कृते इतोपि ज्ञातव्यं चेत् कथं ज्ञातव्यं, किं पठनीयम् इति ते सर्वे अवश्यम् अस्माकं मार्गदर्शनं कर्तुं शक्नुवन्ति। अतः अस्मिन् योगदिनसन्दर्भे अस्माभिः एषः सङ्कल्पः करणीयः। अस्माभिः न्यूनातिन्यूनं संस्कृतभाषायां, संस्कृतवाङ्मये इतोपि अधिकम् अध्ययनम् अस्माभिः करणीयम्। इदानीं प्रकृतं वयं योगविषये किञ्चित् पठामः अथवा अग्रे अन्यत् किमपि पठितुम् इच्छामः, वयं तत्र स्वीकर्तुं शक्नुमः। उत्तरप्रदेशसंस्कृतसंस्थानद्वारा अन्ये ये पाठ्यक्रमाः भवन्ति तत्रापि वयं तत्र अध्ययनं कर्तुं शक्नुमः। अतः तस्य सर्वस्य अध्ययनस्य किं फलम् इत्युक्ते संस्कृतभाषायाः ज्ञानमेव फलम्। समग्रं ज्ञानभण्डारं निहितमस्ति। संस्कृतभाषायां किं नास्ति इत्युक्ते एकं वाक्यमस्ति, यदिहास्ति तदन्यत्र यन्नेहास्ति न तत् क्वचित् इति। महाभारतस्य विषये एतद् वाक्यमस्ति। महाभारते यदस्ति तत् सर्वम् अस्ति, तत्र यत् नास्ति तत् कुत्रापि नास्ति इति वाक्यस्य तात्पर्यम्। एवमेव संस्कृतभाषायाः विषयेपि वयम् एतद् वाक्यं वक्तुं शक्नुमः। संस्कृते किं नास्ति? ते केवलं पूजापाठः, मन्त्राः इत्येव संस्कृतम् इति चिन्तयामः। तथा नास्ति वस्तुतः। संस्कृतभाषायां समग्रः ज्ञानभण्डारः एव निहितः अस्ति। आधुनिकं यद् विज्ञानमस्ति, विज्ञानस्य यानि क्षेत्राणि सन्ति तेषां सर्वेषां विषयेपि प्राचीनभारते बहु संशोधनं कृतमासीत्। तेषां सर्वेषां विषयाणां ग्रन्थाः अपि अस्माभिः प्राप्तुं शक्यन्ते। ये संस्कृतं पठितवन्तः, आधुनिकविज्ञानमपि जानन्ति, तैः तादृशविषये संशोधनं कृतं चेत् इतोपि वयं तद्विषये ज्ञानं प्राप्तुं शक्नुमः। अतः संस्कृतभाषायां विद्यमानः यः ज्ञानभण्डारः अस्ति तस्य अध्ययनम् अस्माभिः अस्मिन् विश्वयोगदिनसन्दर्भे वयम् अध्ययनं कुर्मः इति सङ्कल्पं स्वीकृत्य वयम् अग्रे सरामः इति अहं विस्तरात् विरमामि। धन्यवादः। कोटिशः धन्यवादाः महोदयः। भवतः आशीर्वचनैः वयं सर्वेरपि प्रेरिताः। भवतः मार्गदर्शनं वयं पाथेयरूपेण स्वीकृत्य कार्यं करिष्यामः। पुनः पुण्येन धन्यवादाः। धन्या भारतभूरेषा, धन्यास्माकं परम्परा। सम्प्रति समागतेभ्यः सर्वेभ्यः धन्यताम् आविष्कर्तुम् अहं संस्थानस्य प्रशिक्षिकां दिव्या महोदयां निवेदयामि। सर्वेभ्यो नमो नमः। सत्रस्य प्रेरणादायकेभ्यः
अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं ज्ञापयामि। उत्तर प्रदेश संस्कृत संस्थानस्य योजना प्रमुखेभ्यः प्रधान सहायकेभ्यः श्रीमद्भ्यः भगवान सिंह महोदयेभ्यः धन्यवादं ज्ञापयामि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं ज्ञापयामि। योजना समन्वयके कक्षा प्रबन्धने प्रशिक्षण प्रबन्धने च निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैठानी महोदय, श्री दिव्यरंजन महोदय, सुश्री राधा शर्मा महोदय इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। संचालन सत्रे सकृतवदेभ्यः ओमदत्त महोदय, दीपमाला महोदया, आस्था महोदया, सत्यम मिश्र महोदयश्च एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। अस्माकं कृते योगस्य भाषा संस्कृतम् इति विषये प्रेरणा दातुं डॉक्टर उदयन हेगड़े महोदयेभ्यः कोटिशः धन्यवादं विज्ञापयामि। अस्मिन् कार्यक्रमे मङ्गलाचरणं, गीतिका इति एतेषु भागग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थेभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्य प्राणभूतेभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। ओनः पुण्येन पुनरेकवारं सर्वेभ्यः सादरं धन्यवादाः। नमो नमः। धन्यवादः भगिनी। हरि ओम्। सम्प्रति दीपमाला महोदय किमपि वदति वा? आं महोदय, अस्तु, धन्यवादः। अस्तु, सम्प्रति सत्रमिदं सम्पूर्तिं याति। तत्र आचार्य स्वरूप आचार्य महोदयः अस्ति, सः संस्कृतगीतं गातुम् इच्छति। यत्र चैट् बाक्स् मध्ये लिखितवान् अस्ति वा? स्वरूपाचार्य महोदय अस्ति वा? नास्ति कदाचित्। अस्तु, तर्हि सत्रमिदं सम्पूर्तिं याति। भवन्तः अत्र समागत्य सहभागं कृतवन्तः, अतः भवतां सर्वेषां कृते धन्यवादाः। अधुना शान्तिमन्त्राय अहं प्रतिष्ठितं ओमदत्त द्विवेदी महोदयम् आह्वयामि। महोदय, धन्यवादाः। अस्माकं मुख्य अतिथि महोदयः अस्मान् बोधितवन्तः, वयं सर्वे श्रुतवन्तः। अस्माकम् अत्र वयं प्रेरणासत्रमासीत्, सामूहिकं प्रेरणासत्रं। प्रेरणासत्रात् परमपि अस्माकं कक्षाः भविष्यन्ति। कक्षायाः अन्तिमे अस्माकं परीक्षा अपि भवति। महोदय, अत्र परीक्षानन्तरं ये उत्तीर्णाः भवन्ति 33 अङ्कान् प्राप्नुवन्ति, तथा 15 दिवसं येषाम् उपस्थितिः भवति तेभ्यः संस्थानपक्षतः प्रमाणपत्रं दीयते। तो प्रमाणपत्रं प्राप्तुम् अस्माकं मुख्यं लक्ष्यं नास्ति। वयम् अत्र कक्षायाम् आगत्य पठामः, परीक्षां दद्मः। परीक्षायाः परं किम् अस्माकं कार्यं किं समाप्तं वा न। वयं किं कुर्मः, अस्माकं सम्पर्के ये पारिवारिक जनाः सन्ति, अस्माकं सामाजिक जनाः ये कोऽपि सन्ति, तैः सह वयं चर्चां कुर्मः। तान् अपि बोधयामः यथा उत्तर प्रदेश संस्कृत संस्थानेन एताः योजनाः चलन्ति। तत्र ताः योजनाः निःशुल्करूपेण चलन्ति।
भवन्तः अपि तत्र पञ्जीयनं कुर्वन्तु। पञ्जीयनं कृत्वा स्वकीय समये तदपि किं कुर्वन्ति भवन्तः वदन्ति 7 कक्षा चलति संस्कृत भाषा शिक्षण कक्षा, भवन्तः पञ्जीयनं कुर्वन्तु। तदा ते चिन्तयन्ति मम पार्श्वे 7 समयः नास्ति। तदा अस्माभिः बोधनीयं भवति यत् कक्षाः प्रातः 8 रात्रि 8 पर्यन्तं भिन्न भिन्न समये भिन्न भिन्न प्रशिक्षकैः चलन्ति। तत्र केवलं सत्यं मिश्र महोदयः पाठयन्ति, दीपमाला पाठयति, आस्था पाठयति, दिव्य महोदयः पाठयति न, तत्र बहवः प्रशिक्षकाः सन्ति। ते भिन्न भिन्न रीत्या समानं पाठ्यक्रमं पाठयन्ति इति निश्चितमस्ति। तो तान् सम्यक्तया यदा वयं बोधयामः तदा ते स्वकीये उपलब्धे समये ते किं कुर्वन्ति, पञ्जीयनं कुर्वन्ति। पञ्जीयनं कृत्वा अत्र ऑनलाइन निःशुल्क संस्कृत कक्षायाः आनन्दं स्वीकुर्वन्ति। एतदस्माकं यदा भवति न, यदा कक्षायाः परम् एका गुरुदक्षिणा भवति, अस्माकं शुल्कं किं, संस्थानं शुल्कं न इच्छति। संस्थानं केवलम् एकमेव शुल्कम् इच्छति, यत् एतस्य कक्षायाः या लिङ्क् निर्मिता अस्ति तस्य प्रचारः प्रसारः। प्रतिदिनं वयं कक्षायाम् आगत्य सुभाषितानि पठामः। तर्हि किं कुर्मः, सुभाषितान् पठित्वा सर्वं कार्यं समाप्तं वा न? सुभाषितानि पठित्वा तत्र एकं सुभाषितं प्रतिदिनं विलिख्य तत्र सामाजिकपटले ये सन्ति, यथा वाट्सप् स्टेटस्, फेस्बुक, इंस्टाग्राम, सर्वत्र तत्र भवन्तः प्रेषयन्तु। तत्र प्रचारं प्रसारं कुर्वन्तु। यूट्यूब वीडियो निर्माणमपि कुर्वन्तु। वीडियो निर्मीय अपि भवन्तः प्रचारं कुर्वन्तु। तत्रापि लिखन्तु एतत् सुभाषितं पठितुम् इच्छति, सम्यक् ज्ञातुम् इच्छति चेत् उत्तर प्रदेश संस्कृत संस्थाने पञ्जीयनं कुर्वन्तु। तत्र आगत्य 20 दिवसीयाः कक्षाः चलन्ति, आगत्य पठन्तु भवन्तः इति। एतेन प्रकारेण अपि प्रतिदिनम् एकं सुभाषितं वयं तत्र सामाजिक पटले यत् किमपि प्रचारपटलम् अस्ति तत्र वयं स्थापयामः एव इति संकल्पः। जून मासः चलति, 21 दिनाङ्के तत्र किं भविष्यति, विश्व योग दिवसः। तर्हि किं कुर्मः, केवलं 21 दिनाङ्के उपविश्य दूरवाणी संस्थाप्य 1 घण्टा अथवा 10 निमेषं वयम् उपविश्य योगासनं कुर्मः, समाप्तं वा न। 21 योगं कृत्वा तत्र संकल्पं कुर्मः, यदि अद्यारभ्य प्रतिदिनं 5 निमेषं, 10 निमेषं, 20 निमेषान् यत्किमपि वयं संकल्पं स्वीकुर्मः, प्रतिदिनम् अहं योगं करिष्यामि इति। योगस्य भाषा संस्कृतम् इति विषये अस्माकं मुख्यवक्ता महोदयः अस्मान् बोधितवन्तः। तर्हि संस्कृतम् अपि पठामः। महोदयः उक्तवान् यत् किं, योगः इति योगासनम् एकः एव अर्थः न। अष्टाङ्गयोगं यदा वयं पठामः तदा योगस्य एकः व्यापकः अर्थः अपि अस्ति। तद्विषये अपि वयं ज्ञात्वा तस्य प्रचारं प्रसारम् अपि कुर्मः। तु अद्य वयं संकल्पम् अपि स्वीकुर्मः। प्रथमः संकल्पः, प्रतिदिनं वाट्सएप द्वारा, इंस्टाग्राम द्वारा, फेसबुक द्वारा एकं सुभाषितं तस्य प्रचारः प्रसारः करणीयः। द्वितीयम्, अहम् अत्र ऑनलाइन रूपेण निःशुल्क रूपेण पठामि। मम संपर्के ये केपि ये मित्राणि सन्ति, सामाजिकाः सन्ति, बान्धवाः सन्ति, तान् अपि अत्र अहं योजयिष्यामि। सः अपि अग्रिम मासे अथवा अग्रिम मासे सः पठेत् इति संकल्पः। तृतीयम्, 21 दिनाङ्के विश्व योग दिवसे वयं सर्वे योगासनं कृत्वा संकल्पं स्वीकुर्मः यत् प्रतिदिनं वयं योगासनं कुर्मः एव। अधः अधिकं नहं वदामि। अस्माकं मुख्य अतिथि महोदय अस्माकं मार्गदर्शनं कृतवन्तः।
किमर्थं वयं संस्कृतं पठामः, योगस्य भाषा का अस्ति, संस्कृतमेव किमर्थं योगस्य भाषा अस्ति इति अपि बोधितवन्तः। तर्हि वयमपि अक्षरशः तस्य पालनं कृत्वा अस्माकं जीवनस्य परिवर्तनम् अपि कुर्मः इति उक्त्वा सूचना अपि अस्ति। अद्य वयं सर्वे एकस्मिन् लिङ्क् मध्ये आगतवन्तः। सामूहिकम् अस्माकं प्रेरणासत्रमासीत्। वयं तत्र उपस्थितवन्तः। श्वः आरभ्य प्रत्येकः शिक्षार्थी स्वस्य कक्षायां गमिष्यति, स्वस्य लिङ्क् उपरि गत्वा पठनं करिष्यति, परीक्षायाः सिद्धतां करिष्यति इत्युक्त्वा अहं शान्तिमन्त्रं वदामि। शान्तिमन्त्रद्वारा कक्षायाः एतस्य प्रेरणासत्रस्य समापनं कुर्मः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु, धन्यवादाः। नमो नमः सर्वेभ्यः। महोदय। नमो नमः महोदय। नमो नमः सर्वेभ्यः नमो नमः। नमो नमः। नमस्कारः। सर्वेभ्यो शुभ संध्या।